Chapter 3, Karmayoga or the Yoga of Action, 43 verses. ॐ अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। अर्जुन उवाच। अर्जुन उवाच। ज्यायसि चेत् कर्मणस्ते। ज्यायसि चेत् कर्मणस्ते। ज्यायसि चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। मता बुद्धिर्जनार्दन। मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे माम्। तत्किं कर्मणि घोरे माम्। तत्किं कर्मणि घोरे माम्। नियोजयसि केशव। नियोजयसि केशव। नियोजयसि केशव। व्यामिश्रेणेव वाक्येन। व्यामिश्रेणेव वाक्येन। व्यामिश्रेणेव वाक्येन। बुद्धिं मोहयसीव मे। बुद्धिं मोहयसीव मे। बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य। तदेकं वद निश्चित्य। तदेकं वद निश्चित्य। येन श्रेयोऽहमाप्नुयाम्। येन श्रेयोऽहमाप्नुयाम्। येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच। श्रीभगवानुवाच। लोकेऽस्मिन् द्विविधा निष्ठा। लोकेऽस्मिन् द्विविधा निष्ठा। लोकेऽस्मिन् द्विविधा निष्ठा। पुरा प्रोक्ता मया नघ। पुरा प्रोक्ता मया नघ। पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम्। ज्ञानयोगेन साङ्ख्यानाम्। ज्ञानयोगेन साङ्ख्यानाम्। कर्मयोगेन योगिनाम्। कर्मयोगेन योगिनाम्। कर्मयोगेन योगिनाम्। न कर्मणामनारम्भात्। न कर्मणामनारम्भात्। न कर्मणामनारम्भात्। नैष्कर्म्यं पुरुषोऽश्नुते। नैष्कर्म्यं पुरुषोऽश्नुते। नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यसनादेव। न च सन्न्यसनादेव। न च सन्न्यसनादेव। सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि। न हि कश्चित् क्षणमपि। न हि कश्चित् क्षणमपि। जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म। कार्यते ह्यवशः कर्म। कार्यते ह्यवशः कर्म। सर्वः प्रकृतिजैर्गुणैः। सर्वः प्रकृतिजैर्गुणैः। सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य। कर्मेन्द्रियाणि संयम्य। कर्मेन्द्रियाणि संयम्य। य आस्ते मनसा स्मरन्। य आस्ते मनसा स्मरन्। य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा। इन्द्रियार्थान् विमूढात्मा। इन्द्रियार्थान् विमूढात्मा। मिथ्याचारः स उच्यते। मिथ्याचारः स उच्यते। मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा। यस्त्विन्द्रियाणि मनसा। यस्त्विन्द्रियाणि मनसा। नियम्यारभतेऽर्जुन। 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 कर्मेन्द्रियैः कर्मयोगम्। कर्मेन्द्रियैः कर्मयोगम्। कर्मेन्द्रियैः कर्मयोगम्। असक्तः स विशिष्यते। असक्तः स विशिष्यते। असक्तः स विशिष्यते। नियतं कुरु कर्म त्वम्। नियतं कुरु कर्म त्वम्। नियतं कुरु कर्म त्वम्। कर्मज्यायो ह्यकर्मणः। कर्मज्यायो ह्यकर्मणः। कर्मज्यायो ह्यकर्मणः। शरीरयात्रापि च ते। शरीरयात्रापि च ते। शरीरयात्रापि च ते। न प्रसिद्ध्येद कर्मणः। न प्रसिद्ध्येद कर्मणः। न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। मुक्तसङ्गः समाचर। मुक्तसङ्गः समाचर। मुक्तसङ्गः समाचर। सह यज्ञाः प्रजाः सृष्ट्वा। सह यज्ञाः प्रजाः सृष्ट्वा। सह यज्ञाः प्रजाः सृष्ट्वा। पुरोवाच प्रजापतिः। पुरोवाच प्रजापतिः। पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वम्। अनेन प्रसविष्यध्वम्। अनेन प्रसविष्यध्वम्। एष वोऽस्त्विष्टकामधुक्। एष वोऽस्त्विष्टकामधुक्। एष वोऽस्त्विष्टकामधुक्। देवान् भावयतानेन। देवान् भावयतानेन। देवान् भावयतानेन। ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। परस्परं भावयन्तः। परस्परं भावयन्तः। परस्परं भावयन्तः। श्रेयः परमवाप्स्यथ। श्रेयः परमवाप्स्यथ। श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देव। इष्टान् भोगान् हि वो देव। इष्टान् भोगान् हि वो देव। दास्यन्ते यज्ञभाविताः। दास्यन्ते यज्ञभाविताः। दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो। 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 यो भुङ्क्तेस्तेन एव सः। यो भुङ्क्तेस्तेन एव सः। यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो। यज्ञशिष्टाशिनः सन्तो। यज्ञशिष्टाशिनः सन्तो। मुच्यन्ते सर्वकिल्बिषैः। मुच्यन्ते सर्वकिल्बिषैः। मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा। भुञ्जते ते त्वघं पापा। भुञ्जते ते त्वघं पापा। ये पचन्त्यात्मकारणात्। ये पचन्त्यात्मकारणात्। ये पचन्त्यात्मकारणात्। अन्नाद्भवन्ति भूतानि। अन्नाद्भवन्ति भूतानि। अन्नाद्भवन्ति भूतानि। पर्जन्यादन्नसम्भवः। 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 यज्ञाद्भवति पर्जन्यो। यज्ञाद्भवति पर्जन्यो। यज्ञाद्भवति पर्जन्यो। यज्ञः कर्मसमुद्भवः। यज्ञः कर्मसमुद्भवः। यज्ञः कर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि। कर्म ब्रह्मोद्भवं विद्धि। कर्म ब्रह्मोद्भवं विद्धि। ब्रह्माक्षरसमुद्भवम्। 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 तस्मात् सर्वगतं ब्रह्म। तस्मात् सर्वगतं ब्रह्म। तस्मात् सर्वगतं ब्रह्म। नित्यं यज्ञे प्रतिष्ठितम्। नित्यं यज्ञे प्रतिष्ठितम्। नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम्। नानुवर्तयतीह यः। नानुवर्तयतीह यः। नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो। अघायुरिन्द्रिया रामो। अघायुरिन्द्रिया रामो। मोघं पार्थ स जीवति। मोघं पार्थ स जीवति। मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्यात्। यस्त्वात्मरतिरेव स्यात्। यस्त्वात्मरतिरेव स्यात्। आत्मतृप्तश्च मानवः। आत्मतृप्तश्च मानवः। आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टः। आत्मन्येव च सन्तुष्टः। आत्मन्येव च सन्तुष्टः। तस्य कार्यं न विद्यते। तस्य कार्यं न विद्यते। तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो। नैव तस्य कृतेनार्थो। नैव तस्य कृतेनार्थो। नाकृते नेह कश्चन। नाकृते नेह कश्चन। नाकृते नेह कश्चन। न चास्य सर्वभूतेषु। न चास्य सर्वभूतेषु। न चास्य सर्वभूतेषु। कश्चिदर्थव्यपाश्रयः। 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 तस्मादसक्तः सततम्। तस्मादसक्तः सततम्। तस्मादसक्तः सततम्। कार्यं कर्म समाचर। कार्यं कर्म समाचर। कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म। असक्तो ह्याचरन् कर्म। असक्तो ह्याचरन् कर्म। परमाप्नोति पूरुषः। परमाप्नोति पूरुषः। परमाप्नोति पूरुषः। कर्मणैव हि संसिद्धिम्। कर्मणैव हि संसिद्धिम्। कर्मणैव हि संसिद्धिम्। आस्थिता जनकादयः। आस्थिता जनकादयः। आस्थिता जनकादयः। लोकसङ्ग्रहमेवापि। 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 सम्पश्यन् कर्तुमर्हसि। सम्पश्यन् कर्तुमर्हसि। सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः। यद्यदाचरति श्रेष्ठः। यद्यदाचरति श्रेष्ठः। तत्तदेवेतरो जनः। तत्तदेवेतरो जनः। तत्तदेवेतरो जनः। स यत्प्रमाणं कुरुते। स यत्प्रमाणं कुरुते। स यत्प्रमाणं कुरुते। लोकस्तदनुवर्तते। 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 न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किञ्चन। त्रिषु लोकेषु किञ्चन। त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यम्। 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 वर्त एव च कर्मणि। वर्त एव च कर्मणि। वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयम्। यदि ह्यहं न वर्तेयम्। यदि ह्यहं न वर्तेयम्। जातु कर्मण्यतन्द्रितः। जातु कर्मण्यतन्द्रितः। जातु कर्मण्यतन्द्रितः। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। उत्सीदेयुरिमे लोका। उत्सीदेयुरिमे लोका। उत्सीदेयुरिमे लोका। न कुर्यां कर्म चेदहम्। न कुर्यां कर्म चेदहम्। न कुर्यां कर्म चेदहम्। सङ्करस्य च कर्ता स्याम्। सङ्करस्य च कर्ता स्याम्। सङ्करस्य च कर्ता स्याम्। उपहन्यामि माः प्रजाः। उपहन्यामि माः प्रजाः। उपहन्यामि माः प्रजाः। सक्ताः कर्मण्यविद्वांसो। सक्ताः कर्मण्यविद्वांसो। सक्ताः कर्मण्यविद्वांसो। यथा कुर्वन्ति भारत। यथा कुर्वन्ति भारत। यथा कुर्वन्ति भारत। कुर्याद्विद्वांस्तथा सक्तः। कुर्याद्विद्वांस्तथा सक्तः। कुर्याद्विद्वांस्तथा सक्तः। चिकीर्षुर्लोकसङ्ग्रहम्। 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 न बुद्धिभेदं जनयेत्। न बुद्धिभेदं जनयेत्। न बुद्धिभेदं जनयेत्। अज्ञानां कर्मसङ्गिनाम्। अज्ञानां कर्मसङ्गिनाम्। अज्ञानां कर्मसङ्गिनाम्। जोषयेत् सर्वकर्माणि। जोषयेत् सर्वकर्माणि। जोषयेत् सर्वकर्माणि। विद्वान् युक्तः समाचरन्। विद्वान् युक्तः समाचरन्। विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियमाणानि। प्रकृतेः क्रियमाणानि। प्रकृतेः क्रियमाणानि। गुणैः कर्माणि सर्वशः। गुणैः कर्माणि सर्वशः। गुणैः कर्माणि सर्वशः। अहङ्कारविमूढात्मा। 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 कर्ताहमिति मन्यते। कर्ताहमिति मन्यते। कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। गुणकर्म विभागयोः। गुणकर्म विभागयोः। गुणकर्म विभागयोः। गुणा गुणेषु वर्तन्त। गुणा गुणेषु वर्तन्त। गुणा गुणेषु वर्तन्त। इति मत्वा न सज्जते। इति मत्वा न सज्जते। इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढाः। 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 सज्जन्ते गुणकर्मसु। सज्जन्ते गुणकर्मसु। सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान्। तान् कृत्स्नविदो मन्दान्। तान् कृत्स्नविदो मन्दान्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। मयि सर्वाणि कर्माणि। मयि सर्वाणि कर्माणि। मयि सर्वाणि कर्माणि। सन्न्यस्याध्यात्मचेतसा। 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 निराशीर्निर्ममो भूत्वा। निराशीर्निर्ममो भूत्वा। निराशीर्निर्ममो भूत्वा। युध्यस्व विगतज्वरः। युध्यस्व विगतज्वरः। युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यम्। ये मे मतमिदं नित्यम्। ये मे मतमिदं नित्यम्। अनुतिष्ठन्ति मानवाः। अनुतिष्ठन्ति मानवाः। अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तो। श्रद्धावन्तो न सूयन्तो। श्रद्धावन्तो न सूयन्तो। मुच्यन्ते तेऽपि कर्मभिः। मुच्यन्ते तेऽपि कर्मभिः। मुच्यन्ते तेऽपि कर्मभिः। ये त्वेददभ्यसूयन्तो। ये त्वेददभ्यसूयन्तो। ये त्वेददभ्यसूयन्तो। नानुतिष्ठन्ति मे मतम्। नानुतिष्ठन्ति मे मतम्। नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढांस्तान्। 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 विद्धि नष्टान चेतसः। विद्धि नष्टान चेतसः। विद्धि नष्टान चेतसः। सदृशं चेष्टते स्वस्याः। सदृशं चेष्टते स्वस्याः। सदृशं चेष्टते स्वस्याः। प्रकृतेर्ज्ञानवानपि। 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 प्रकृतिं यान्ति भूतानि। प्रकृतिं यान्ति भूतानि। प्रकृतिं यान्ति भूतानि। निग्रहः किं करिष्यति। निग्रहः किं करिष्यति। निग्रहः किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे। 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 रागद्वेषौ व्यवस्थितौ। रागद्वेषौ व्यवस्थितौ। रागद्वेषौ व्यवस्थितौ। तयोर्न वशमागच्छेत्। तयोर्न वशमागच्छेत्। तयोर्न वशमागच्छेत्। तौ ह्यस्य परिपन्थिनौ। तौ ह्यस्य परिपन्थिनौ। तौ ह्यस्य परिपन्थिनौ। श्रेयान् स्वधर्मो विगुणः। श्रेयान् स्वधर्मो विगुणः। श्रेयान् स्वधर्मो विगुणः। परधर्मात् स्वनुष्ठितात्। परधर्मात् स्वनुष्ठितात्। परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः। स्वधर्मे निधनं श्रेयः। स्वधर्मे निधनं श्रेयः। परधर्मो भयावहः। परधर्मो भयावहः। परधर्मो भयावहः। अर्जुन उवाच। अर्जुन उवाच। अथ केन प्रयुक्तोऽयम्। अथ केन प्रयुक्तोऽयम्। अथ केन प्रयुक्तोऽयम्। पापं चरति पूरुषः। पापं चरति पूरुषः। पापं चरति पूरुषः। अनिच्छन्नपि वार्ष्णेय। अनिच्छन्नपि वार्ष्णेय। अनिच्छन्नपि वार्ष्णेय। बलादिव नियोजितः। बलादिव नियोजितः। बलादिव नियोजितः। श्रीभगवानुवाच। श्रीभगवानुवाच। काम एष क्रोध एषः। काम एष क्रोध एषः। काम एष क्रोध एषः। रजोगुणसमुद्भवः। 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 महाशनो महापाप्मा। महाशनो महापाप्मा। महाशनो महापाप्मा। विध्येनमिह वैरिणम्। विध्येनमिह वैरिणम्। विध्येनमिह वैरिणम्। धूमेनाव्रियते वह्निः। धूमेनाव्रियते वह्निः। धूमेनाव्रियते वह्निः। यथादर्शो मलेन च। यथादर्शो मलेन च। यथादर्शो मलेन च। यथोल्बेनावृतो गर्भः। यथोल्बेनावृतो गर्भः। यथोल्बेनावृतो गर्भः। तथा तेनेदमावृतम्। तथा तेनेदमावृतम्। तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन। आवृतं ज्ञानमेतेन। आवृतं ज्ञानमेतेन। ज्ञानिनो नित्यवैरिणा। ज्ञानिनो नित्यवैरिणा। ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय। कामरूपेण कौन्तेय। कामरूपेण कौन्तेय। दुष्पूरेणानलेन च। दुष्पूरेणानलेन च। दुष्पूरेणानलेन च। इन्द्रियाणि मनो बुद्धिः। इन्द्रियाणि मनो बुद्धिः। इन्द्रियाणि मनो बुद्धिः। अस्याधिष्ठानमुच्यते। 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 एतैर्विमोहयत्येष। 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 ज्ञानमावृत्य देहिनम्। ज्ञानमावृत्य देहिनम्। ज्ञानमावृत्य देहिनम्। तस्मात् त्वमिन्द्रियाण्यादौ। तस्मात् त्वमिन्द्रियाण्यादौ। तस्मात् त्वमिन्द्रियाण्यादौ। नियम्य भरतर्षभ। नियम्य भरतर्षभ। नियम्य भरतर्षभ। पाप्मानं प्रजहिह्येनम्। पाप्मानं प्रजहिह्येनम्। पाप्मानं प्रजहिह्येनम्। ज्ञानविज्ञाननाशनम्। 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 इन्द्रियाणि पराण्याहुः। इन्द्रियाणि पराण्याहुः। इन्द्रियाणि पराण्याहुः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। यो बुद्धेः परतस्तु सः। यो बुद्धेः परतस्तु सः। यो बुद्धेः परतस्तु सः। एवं बुद्धेः परं बुद्ध्वा। एवं बुद्धेः परं बुद्ध्वा। एवं बुद्धेः परं बुद्ध्वा। संस्तभ्यात्मानमात्मना। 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 जहि शत्रुं महाबाहो। जहि शत्रुं महाबाहो। जहि शत्रुं महाबाहो। कामरूपं दुरासदम्। कामरूपं दुरासदम्। कामरूपं दुरासदम्। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु। इति श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। कर्मयोगो नाम। कर्मयोगो नाम। तृतीयोऽध्यायः। तृतीयोऽध्यायः। Chapter 4, the Yoga of Knowledge as well as the Disciplines of Action and Knowledge. 42 verses. अथ चतुर्थोऽध्यायः। अथ चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इमं विवस्वते योगम्। इमं विवस्वते योगम्। इमं विवस्वते योगम्। प्रोक्तवानहमव्ययम्। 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 विवस्वान्मनवे प्राह। विवस्वान्मनवे प्राह। विवस्वान्मनवे प्राह। मनुरिक्ष्वाकवे ब्रवीत्। मनुरिक्ष्वाकवे ब्रवीत्। मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम्। एवं परम्परा प्राप्तम्। एवं परम्परा प्राप्तम्। इमं राजर्षयो विदुः। इमं राजर्षयो विदुः। इमं राजर्षयो विदुः। सकाले नेह महता। सकाले नेह महता। सकाले नेह महता। योगो नष्टः परन्तप। योगो नष्टः परन्तप। योगो नष्टः परन्तप। स एवायं मया तेऽद्य। स एवायं मया तेऽद्य। स एवायं मया तेऽद्य। योगः प्रोक्तः पुरातनः। योगः प्रोक्तः पुरातनः। योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति। भक्तोऽसि मे सखा चेति। भक्तोऽसि मे सखा चेति। रहस्यं ह्येतदुत्तमम्। रहस्यं ह्येतदुत्तमम्। रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच। अर्जुन उवाच। अपरं भवतो जन्म। अपरं भवतो जन्म। अपरं भवतो जन्म। परं जन्म विवस्वतः। परं जन्म विवस्वतः। परं जन्म विवस्वतः। कथमेतद्विजानीयाम्। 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 त्वमादौ प्रोक्तवानिति। त्वमादौ प्रोक्तवानिति। त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच। श्रीभगवानुवाच। बहूनि मे व्यतीतानि। बहूनि मे व्यतीतानि। बहूनि मे व्यतीतानि। जन्मानि तव चार्जुन। जन्मानि तव चार्जुन। जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि। तान्यहं वेद सर्वाणि। तान्यहं वेद सर्वाणि। न त्वं वेत्थ परन्तप। न त्वं वेत्थ परन्तप। न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा। अजोऽपि सन्नव्ययात्मा। अजोऽपि सन्नव्ययात्मा। भूतानामीश्वरोऽपि सन्। भूतानामीश्वरोऽपि सन्। भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय। प्रकृतिं स्वामधिष्ठाय। प्रकृतिं स्वामधिष्ठाय। सम्भवाम्यात्ममायया। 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 यदा यदा हि धर्मस्य। यदा यदा हि धर्मस्य। यदा यदा हि धर्मस्य। ग्लानिर्भवति भारत। ग्लानिर्भवति भारत। ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य। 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 तदात्मानं सृजाम्यहम्। तदात्मानं सृजाम्यहम्। तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां। परित्राणाय साधूनां। परित्राणाय साधूनां। विनाशाय च दुष्कृतां। विनाशाय च दुष्कृतां। विनाशाय च दुष्कृतां। धर्मसंस्थापनार्थाय। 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 सम्भवामि युगे युगे। सम्भवामि युगे युगे। सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम्। जन्म कर्म च मे दिव्यम्। जन्म कर्म च मे दिव्यम्। एवं यो वेत्ति तत्त्वतः। एवं यो वेत्ति तत्त्वतः। एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म। त्यक्त्वा देहं पुनर्जन्म। त्यक्त्वा देहं पुनर्जन्म। नैति मामेति सोऽर्जुन। नैति मामेति सोऽर्जुन। नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा। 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 मन्मया मामुपाश्रिताः। मन्मया मामुपाश्रिताः। मन्मया मामुपाश्रिताः। बहवो ज्ञानतपसा। बहवो ज्ञानतपसा। बहवो ज्ञानतपसा। पूता मद्भावमागताः। पूता मद्भावमागताः। पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते। ये यथा मां प्रपद्यन्ते। ये यथा मां प्रपद्यन्ते। तांस्तथैव भजाम्यहम्। तांस्तथैव भजाम्यहम्। तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणां सिद्धिम्। काङ्क्षन्तः कर्मणां सिद्धिम्। काङ्क्षन्तः कर्मणां सिद्धिम्। यजन्त इह देवताः। यजन्त इह देवताः। यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके। क्षिप्रं हि मानुषे लोके। क्षिप्रं हि मानुषे लोके। सिद्धिर्भवति कर्मजा। सिद्धिर्भवति कर्मजा। सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टम्। चातुर्वर्ण्यं मया सृष्टम्। चातुर्वर्ण्यं मया सृष्टम्। गुणकर्म विभागशः। गुणकर्म विभागशः। गुणकर्म विभागशः। तस्य कर्तारमपि माम्। तस्य कर्तारमपि माम्। तस्य कर्तारमपि माम्। विद्ध्यकर्तारमव्ययम्। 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 न मां कर्माणि लिम्पन्ति। न मां कर्माणि लिम्पन्ति। न मां कर्माणि लिम्पन्ति। न मे कर्मफले स्पृहा। न मे कर्मफले स्पृहा। न मे कर्मफले स्पृहा। इति मां योऽभिजानाति। इति मां योऽभिजानाति। इति मां योऽभिजानाति। कर्मभिर्न स बध्यते। कर्मभिर्न स बध्यते। कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म। एवं ज्ञात्वा कृतं कर्म। एवं ज्ञात्वा कृतं कर्म। पूर्वैरपि मुमुक्षुभिः। पूर्वैरपि मुमुक्षुभिः। पूर्वैरपि मुमुक्षुभिः। कुरु कर्मैव तस्मात् त्वम्। कुरु कर्मैव तस्मात् त्वम्। कुरु कर्मैव तस्मात् त्वम्। पूर्वैः पूर्वतरं कृतम्। पूर्वैः पूर्वतरं कृतम्। पूर्वैः पूर्वतरं कृतम्। किं कर्म किमकर्मेति। किं कर्म किमकर्मेति। किं कर्म किमकर्मेति। कवयोऽप्यत्र मोहिताः। कवयोऽप्यत्र मोहिताः। कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि। तत्ते कर्म प्रवक्ष्यामि। तत्ते कर्म प्रवक्ष्यामि। यज्ञात्वा मोक्ष्यसे शुभात्। यज्ञात्वा मोक्ष्यसे शुभात्। यज्ञात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यम्। कर्मणो ह्यपि बोद्धव्यम्। कर्मणो ह्यपि बोद्धव्यम्। बोद्धव्यं च विकर्मणः। बोद्धव्यं च विकर्मणः। बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यम्। अकर्मणश्च बोद्धव्यम्। अकर्मणश्च बोद्धव्यम्। गहना कर्मणो गतिः। गहना कर्मणो गतिः। गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत्। कर्मण्यकर्म यः पश्येत्। कर्मण्यकर्म यः पश्येत्। अकर्मणि च कर्म यः। अकर्मणि च कर्म यः। अकर्मणि च कर्म यः। स बुद्धिमान् मनुष्येषु। स बुद्धिमान् मनुष्येषु। स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् स युक्तः कृत्स्नकर्मकृत् स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः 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 ज्ञानाग्निदग्धकर्माणम् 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 तमाहुः पण्डितम् बुधाः तमाहुः पण्डितम् बुधाः तमाहुः पण्डितम् बुधाः त्यक्त्वा कर्मफलासङ्गम् त्यक्त्वा कर्मफलासङ्गम् त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः नित्यतृप्तो निराश्रयः नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि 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 नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः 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 शारीरं केवलं कर्म शारीरं केवलं कर्म शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो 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 द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च समः सिद्धावसिद्धौ च समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते कृत्वापि न निबध्यते कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य गतसङ्गस्य मुक्तस्य गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः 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 यज्ञायाचरतः कर्म यज्ञायाचरतः कर्म यज्ञायाचरतः कर्म समग्रं प्रविलीयते समग्रं प्रविलीयते समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्मार्पणं ब्रह्म हविः ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ब्रह्मकर्म समाधिना ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञम् दैवमेवापरे यज्ञम् दैवमेवापरे यज्ञम् योगिनः पर्युपासते योगिनः पर्युपासते योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञम् ब्रह्माग्नावपरे यज्ञम् ब्रह्माग्नावपरे यज्ञम् यज्ञेनैवोपजुह्वति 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 श्रोत्रादीनीन्द्रियाण्यन्ये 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 संयमाग्निषु जुह्वति संयमाग्निषु जुह्वति संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य शब्दादीन् विषयानन्या शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति इन्द्रियाग्निषु जुह्वति। इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि। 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 प्राणकर्माणि चापरे। प्राणकर्माणि चापरे। प्राणकर्माणि चापरे। आत्मसंयमयोगाग्नौ। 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 जुह्वति ज्ञानदीपिते। जुह्वति ज्ञानदीपिते। जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपो यज्ञा। द्रव्ययज्ञास्तपो यज्ञा। द्रव्ययज्ञास्तपो यज्ञा। योगयज्ञास्तथा परे। योगयज्ञास्तथा परे। योगयज्ञास्तथा परे। स्वाध्यायज्ञानयज्ञाश्च। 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 यतयः संशितव्रताः। यतयः संशितव्रताः। यतयः संशितव्रताः। अपाने जुह्वति प्राणम्। अपाने जुह्वति प्राणम्। अपाने जुह्वति प्राणम्। प्राणे पानं तथा परे। प्राणे पानं तथा परे। प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा। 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 प्राणायामपरायणाः। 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 अपरे नियताहाराः। अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो। सर्वेऽप्येते यज्ञविदो। सर्वेऽप्येते यज्ञविदो। यज्ञक्षपितकल्मषाः। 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 यज्ञशिष्टामृतभुजो। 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 यान्ति ब्रह्म सनातनम्। यान्ति ब्रह्म सनातनम्। यान्ति ब्रह्म सनातनम्। नायं लोकोऽस्त्ययज्ञस्य। नायं लोकोऽस्त्ययज्ञस्य। नायं लोकोऽस्त्ययज्ञस्य। कुतोऽन्यः कुरु सत्तम। कुतोऽन्यः कुरु सत्तम। कुतोऽन्यः कुरु सत्तम। एवं बहुविधा यज्ञा। एवं बहुविधा यज्ञा। एवं बहुविधा यज्ञा। वितता ब्रह्मणो मुखे। वितता ब्रह्मणो मुखे। वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान्। कर्मजान् विद्धितान् सर्वान्। कर्मजान् विद्धितान् सर्वान्। एवं ज्ञात्वा विमोक्ष्यसे। एवं ज्ञात्वा विमोक्ष्यसे। एवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्यज्ञात्। श्रेयान् द्रव्यमयाद्यज्ञात्। श्रेयान् द्रव्यमयाद्यज्ञात्। ज्ञानयज्ञः परन्तप। ज्ञानयज्ञः परन्तप। ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ। सर्वं कर्माखिलं पार्थ। सर्वं कर्माखिलं पार्थ। ज्ञाने परिसमाप्यते। ज्ञाने परिसमाप्यते। ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन। तद्विद्धि प्रणिपातेन। तद्विद्धि प्रणिपातेन। परिप्रश्नेन सेवया। परिप्रश्नेन सेवया। परिप्रश्नेन सेवया। उपदेक्ष्यन्ति ते ज्ञानम्। उपदेक्ष्यन्ति ते ज्ञानम्। उपदेक्ष्यन्ति ते ज्ञानम्। ज्ञानिनस्तत्त्वदर्शिनः। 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 यज्ञात्वा न पुनर्मोहम्। यज्ञात्वा न पुनर्मोहम्। यज्ञात्वा न पुनर्मोहम्। एवं यास्यसि पाण्डव। एवं यास्यसि पाण्डव। एवं यास्यसि पाण्डव। येन भूतान्यशेषेण। येन भूतान्यशेषेण। येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि द्रक्ष्यस्यात्मन्यथो मयि द्रक्ष्यस्यात्मन्यथो मयि। अपि चेदसि पापेभ्यः अपि चेदसि पापेभ्यः अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वेभ्यः पापकृत्तमः सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव सर्वं ज्ञानप्लवेनैव सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि वृजिनं सन्तरिष्यसि वृजिनं सन्तरिष्यसि। यथैधांसि समिद्धोऽग्निः यथैधांसि समिद्धोऽग्निः यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन भस्मसात् कुरुतेऽर्जुन भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि ज्ञानाग्निः सर्वकर्माणि ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा भस्मसात् कुरुते तथा भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशम् न हि ज्ञानेन सदृशम् न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते पवित्रमिह विद्यते पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः तत्स्वयं योगसंसिद्धः तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति कालेनात्मनि विन्दति कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानम् श्रद्धावान् लभते ज्ञानम् श्रद्धावान् लभते ज्ञानम् तत्परः संयतेन्द्रियः तत्परः संयतेन्द्रियः तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम् ज्ञानं लब्ध्वा परां शान्तिम् ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अचिरेणाधिगच्छति अचिरेणाधिगच्छति। अज्ञश्चाश्रद्धधानश्च अज्ञश्च श्रद्धधानश्च अज्ञश्च श्रद्धधानश्च संशयात्मा विनश्यति संशयात्मा विनश्यति संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो नायं लोकोऽस्ति न परो नायं लोकोऽस्ति न परो न सुखं संशयात्मनः न सुखं संशयात्मनः न सुखं संशयात्मनः। योगसंन्यस्तकर्माणम् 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 ज्ञानसञ्छिन्नसंशयम् ज्ञानसञ्छिन्नसंशयम् ज्ञानसञ्छिन्नसंशयम्। आत्मवन्तं न कर्माणि आत्मवन्तं न कर्माणि आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय निबध्नन्ति धनञ्जय निबध्नन्ति धनञ्जय। तस्मादज्ञानसम्भूतम् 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 हृत्स्थं ज्ञानासिनात्मनः हृत्स्थं ज्ञानासिनात्मनः हृत्स्थं ज्ञानासिनात्मनः। छित्त्वैनं संशयं योगम् छित्त्वैनं संशयं योगम् छित्त्वैनं संशयं योगम्। आतिष्ठोत्तिष्ठ भारत आतिष्ठोत्तिष्ठ भारत आतिष्ठोत्तिष्ठ भारत। ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः।